संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने क्रमवाचक शब्दों का तीनों लिंगों में प्रयोग करना सीखा। इस पाठ में हम पहले उनका अभ्यास करेंगे और उसके बाद क्रियापदों का अध्ययन करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं प्रथमः द्वितीयः इत्यादि शब्दान् ज्ञातवन्तः। इदानीं कानिचन वाक्यानि वदामः वा? श्रीरामचन्द्रः दशरथस्य प्रथमः पुत्रः। उत्तमम्। सन्दीपः वेदमन्त्रस्पर्धायां प्रथमं स्थानं प्राप्तवान्। उत्तमम्। परीक्षायाम् अहं तृतीयं स्थानं प्राप्तवान्। उत्तमम्। दशमकक्षायां नवमः पाठः सत्यहरिश्चन्द्रः। अहं मम पितुः द्वितीयः पुत्रः। तृतीयः वेदः सामवेदः। ब्रह्माण्डस्य प्रथमा भाषा संस्कृतभाषा। वाल्मीकि प्रथमः कविः। वाल्मीकिः कतमः कविः? वाल्मीकिः प्रथमः कविः। आयुर्वेदः पञ्चमः वेदः इति कथयन्ति। राकेश शर्मा भारतस्य प्रथमः गगनयात्री। उत्तमम्। आर्यभट्टः भारतस्य प्रथमः उपग्रहः। उत्तमम्। दशरथस्य द्वितीया पत्नी सुमित्रा। उत्तमम्। आर्याम्बायाः प्रथमः पुत्रः शङ्कराचार्यः। अहं धावनस्पर्धायां प्रथमं स्थानं प्राप्तवती। भीमः पाण्डवेषु द्वितीयः। उत्तमम्। कुम्भकर्णः रावणस्य प्रथमः अनुजः। उत्तमम्। शत्रुघ्नः दशरथस्य चतुर्थः पुत्रः। उत्तमम्। अद्य तृतीयः दिनाङ्कः इति चिन्तयन्तु। श्वः कः दिनाङ्कः? श्वः चतुर्थः दिनाङ्कः। ह्यः कः दिनाङ्कः? ह्यः द्वितीयः दिनाङ्कः। परह्यः कः दिनाङ्कः? परह्यः प्रथमः दिनाङ्कः। अद्य कः दिनाङ्कः? अद्य तृतीयः दिनाङ्कः। श्वः कः दिनाङ्कः? श्वः चतुर्थः दिनाङ्कः। परश्वः कः दिनाङ्कः? परश्वः पञ्चमः दिनाङ्कः। उत्तमम्। अद्य कः दिनाङ्कः? अद्य तृतीयः दिनाङ्कः। ह्यः कः दिनाङ्कः? ह्यः द्वितीयः दिनाङ्कः। ह्यः द्वितीयः दिनाङ्कः। पुनः वदतु। ह्यः द्वितीयः दिनाङ्कः। अद्य षष्ठी तिथिः। ह्यः का तिथिः? ह्यः पञ्चमी तिथिः। श्वः का तिथिः? श्वः सप्तमी तिथिः। परश्वः का तिथिः? परश्वः अष्टमी तिथिः। अद्य का तिथिः? अद्य षष्ठी तिथिः। ह्यः का तिथिः? ह्यः पञ्चमी तिथिः। परह्यः का तिथिः? परह्यः चतुर्थी तिथिः। उत्तमम्। अद्य का तिथिः? अद्य षष्ठी तिथिः। श्वः का तिथिः? श्वः सप्तमी तिथिः। भवान् कतमः पुत्रः? अहं प्रथमः पुत्रः। उत्तमम्। भवान् कतमः पुत्रः? अहं तृतीयः पुत्रः। भवान् कतमः पुत्रः? अहं पञ्चमः पुत्रः। भवान् कतमः पुत्रः? अहं द्वितीयः पुत्रः। भवती कतमा पुत्री? अहं द्वितीया पुत्री। उत्तमम्। भवती कतमा पुत्री? अहं चतुर्थी पुत्री। भवती कतमा पुत्री? अहं पञ्चमी पुत्री। उत्तमम्। भवती कतमा पुत्री? अहं प्रथमा पुत्री। इदानीं क्रियापदानां विशेष अभ्यासं कुर्मः। तदर्थम् आरम्भे किञ्चित् पुनस्मरणं कुर्मः। अहम् एकवचने एकं वाक्यं वदामि, तस्य एव बहुवचनरूपमपि वदामि। यथा बालकः विद्यालयं गच्छति, बालकाः विद्यालयं गच्छन्ति, बालिका पुस्तकं पठति, बालिकाः पुस्तकं पठन्ति। एवम् एकवचने एकं वाक्यं, तस्य एव बहुवचने वाक्यं। वदन्ति वा? सः क्षीरं पिबति, ते क्षीरं पिबन्ति। उत्तमम्। सा शीघ्रं लिखति, ताः शीघ्रं लिखन्ति। उत्तमम्। बालिका श्लोकं पठति, बालिकाः श्लोकं पठन्ति। सा वस्त्रं क्षालयति, ताः वस्त्रं क्षालयन्ति। उत्तमम्।
गुरुकुले आचार्यः संस्कृतं पाठयति गुरुकुले आचार्याः संस्कृतं पाठयन्ति उत्तमम् सा लड्डुकं खादति ताः लड्डुकं खादन्ति उत्तमम् बालकः गीतं गायति बालकाः गीतं गायन्ति उत्तमम् सः कृष्णफलके लिखति ते कृष्णफलके लिखन्ति गृहे मूषिकः अस्ति गृहे मूषिकाः सन्ति देशभक्तः युद्धं करोति देशभक्ताः युद्धं कुर्वन्ति अश्वः मार्गे धावति अश्वाः मार्गे धावन्ति भक्तः स्तोत्रं पठति भक्ताः स्तोत्रं पठन्ति व्याघ्रः वने वसति व्याघ्राः वने वसन्ति बालकः क्रीडाङ्गणे क्रीडति बालकाः क्रीडाङ्गणे क्रीडन्ति बालिका हसति बालिकाः हसन्ति सः तर्जयति ते तर्जयन्ति एषा देवं स्मरति एताः देवं स्मरन्ति। अब तक आप ये जान गए होंगे कि इन क्रियापदों के एक वचन और बहुवचन रूपों में ज़्यादा भेद नहीं है, लेकिन कुछ क्रियापदों के बहुवचन रूप में परिवर्तन होता है, जैसे जानाति, जानन्ति, क्रीणाति, क्रीणन्ति इत्यादि। अब इसके बारे में थोड़ा अभ्यास करेंगे। गच्छति गच्छन्ति पठति पठन्ति लिखति लिखन्ति वदति वदन्ति खादति खादन्ति गायति गायन्ति तिष्ठति उत्तिष्ठन्ति वदति वदन्ति उपविशति उपविशन्ति धरति धरन्ति क्रीडति क्रीडन्ति एतानि सरलानि रूपाणि भवन्तः जानन्ति, समानरूपाणि, परन्तु कतिचन विशिष्ट क्रियापदानि सन्ति। उदाहरणार्थं करोति करोति कुर्वन्ति, जानाति जानाति जानन्ति, शृणोति शृणोति शृण्वन्ति एवं विशिष्टानि क्रियापदानि सन्ति। तेषां विशेष अभ्यासं कुर्मः। अत्र कतिचन विशिष्ट क्रियापदानि सन्ति, एतेषाम् अभ्यासं कुर्मः। अहम् एकवचने पठामि, भवन्तः बहुवचनरूपाणि पठन्तु। अहम् एकवचनं पठामि, भवन्तः बहुवचनरूपाणि पठन्तु। जानाति जानन्ति करोति कुर्वन्ति शृणोति शृण्वन्ति ददाति ददति स्वीकरोति स्वीकुर्वन्ति गृह्णाति गृह्णन्ति शक्नोति शक्नुवन्ति रोदिति रुदन्ति। इदानीं यं पृच्छामि सः वदतु। जानाति जानन्ति करोति कुर्वन्ति शृणोति शृण्वन्ति ददाति ददति स्वीकरोति स्वीकुर्वन्ति क्रीणाति क्रीणन्ति गृह्णाति गृह्णन्ति शक्नोति शक्नुवन्ति रोदिति रुदन्ति शक्नोति शक्नुवन्ति गृह्णाति गृह्णन्ति ददाति ददति स्वीकरोति स्वीकुर्वन्ति करोति कुर्वन्ति जानाति जानन्ति क्रीणाति क्रीणन्ति गृह्णाति गृह्णन्ति गृह्णाति गृह्णन्ति। इदानीम् एतेषां वाक्यप्रयोगं कुर्मः। यथा युवकः नूतनं वाहनं क्रीणाति, एतस्य एव बहुवचनरूपं युवकाः नूतनवाहनं क्रीणन्ति। वृद्धः कार्यं कर्तुं न शक्नोति, वृद्धाः कार्यं कर्तुं न शक्नुवन्ति। एवम् इदानीं भवन्तः वाक्यद्वयं वदन्ति। एकं वाक्यम् एकवचने, तस्यैव बहुवचने अन्यत् वाक्यं। ज्ञातं वा? वदन्ति वा? शिशुः रोदिति शिशवः रुदन्ति। उत्तमम्। आचार्यः वेदाध्ययनं करोति आचार्याः वेदाध्ययनं कुर्वन्ति। उत्तमम्। जनः आकाशवाणीं शृणोति
जनाः आकाशवाणीं शृण्वन्ति बालकः पुस्तकं क्रीणाति बालकाः पुस्तकं क्रीणन्ति उत्तमम् सः प्रश्नस्य उत्तरं जानाति ते प्रश्नस्य उत्तरं जानन्ति उत्तमम् देवः वरं ददाति देवाः वरं ददति छात्रः ज्ञानं स्वीकरोति छात्राः ज्ञानं स्वीकुर्वन्ति पुरुषः कार्यं कर्तुं शक्नोति पुरुषाः कार्यं कर्तुं शक्नुवन्ति बालकः कार्यं करोति बालकाः कार्यं कुर्वन्ति सा वस्त्रं क्रीणाति ताः वस्त्रं क्रीणन्ति सा मनश्शास्त्रं पठितुं शक्नोति ताः मनश्शास्त्रं पठितुं शक्नुवन्ति सा दण्डं गृह्णाति ताः दण्डं गृह्णन्ति उत्तमम् सा गीतं शृणोति ताः गीतं शृण्वन्ति धेनुः क्षीरं ददाति धेनवः क्षीरं ददति उत्तमम् बालिका नृत्यं करोति बालिकाः नृत्यं कुर्वन्ति सा पुस्तकं स्वीकरोति ताः पुस्तकं स्वीकुर्वन्ति उत्तमम् शिष्यः वेदमन्त्रं शृणोति शिष्याः वेदमन्त्रं शृण्वन्ति उत्तमम् इदानीम् अहम् एकवचने वाक्यानि वदामि भवन्तः बहुवचने परिवर्त्य वदन्तु बालकः विषयं जानाति सः सत्कार्यं करोति बालकः वार्तां न शृणोति धनिकः धनं ददाति सः यानं न स्वीकरोति बालिका शाटिकां क्रीणाति सः दण्डं न गृह्णाति सः कार्यं कर्तुं शक्नोति बालिका रोदिति सः सत्कार्यं न करोति बालिका वार्तां न शृणोति महिला शाटिकां न क्रीणाति एवमेव अहं विद्यालयं गच्छामि वयं विद्यालयं गच्छामः अहं पुस्तकं पठामि वयं पुस्तकं पठामः अहं कन्दुकेन क्रीडामि वयं कन्दुकेन क्रीडामः एवम् एकवारम् एकवचनवाक्यम् अनन्तरं बहुवचनवाक्यं वदन्ति वा वदन्तु अहं जलं पिबामि वयं जलं पिबामः अहं गीतं गायामि वयं गीतं गायामः अहं पुस्तकं नयामि वयं पुस्तकं नयामः अहं रामायणं पठामि वयं रामायणं पठामः अहं प्रतिदिनं मन्दिरं गच्छामि वयं प्रतिदिनं मन्दिरं गच्छामः अहं रोटिकां खादामि वयं रोटिकां खादामः अहं मैसूरुनगरे अटामि वयं मैसूरुनगरे अटामः अहं कथां लिखामि वयं कथां लिखामः अहं न क्रीडामि वयं न क्रीडामः उत्तमम् अहं शिरसि तैलं स्थापयामि वयं शिरसि तैलं स्थापयामः उत्तमम् अहं चित्रं लिखामि वयं चित्रं लिखामः उत्तमम् अहं स्तोत्रं वदामि वयं स्तोत्रं वदामः अहं नृत्यं पश्यामि वयं नृत्यं पश्यामः अहं न तर्जयामि वयं न तर्जयामः उच्चैः वदतु अहं न तर्जयामि वयं न तर्जयामः अहं विद्यालयं गच्छामि वयं विद्यालयं गच्छामः अहं देवं स्मरामि वयं देवं स्मरामः एतानि अत्यन्तं सरलानि भवन्तः सर्वे सम्यक् जानन्ति इदानीं विशिष्टक्रियापदानाम् अभ्यासं कुर्मः
अहम् एतानि पठामि, भवन्तः बहुवचनरूपाणि पठन्तु। जानामि, जानीमः, करोमि, कुर्मः, शृणोमि, शृण्मः, ददामि, दद्मः, स्वीकरोमि, स्वीकुर्मः, गृह्णामि, गृह्णीमः, गृह्णामि, गृह्णीमः, उत्तमम्। शक्नोमि, शक्नुमः, शक्नोमि, शक्नुमः, रोदिमि, रुदिमः, जानामि, जानीमः, करोमि, कुर्मः, शृणोमि, शृण्मः, ददामि, दद्मः, स्वीकरोमि, स्वीकुर्मः, क्रीणामि, क्रीणीमः, गृह्णामि, गृह्णीमः, शक्नोमि, शक्नुमः, रोदिमि, रुदिमः। इदानीम् एतेषां प्रयोगं वाक्ये कुर्मः। यथा अहं क्रीडितुं शक्नोमि, वयं क्रीडितुं शक्नुमः। अहं कदापि दण्डं न गृह्णामि, वयं कदापि दण्डं न गृह्णीमः। एतादृशानि वाक्यानि वदन्ति वा? अहं मार्गं जानामि, वयं मार्गं जानीमः। उत्तमम्। अहं पुस्तकं स्वीकरोमि, वयं पुस्तकं स्वीकुर्मः। उत्तमम्। अहं न रोदिमि, वयं न रुदिमः। पुनः वदतु। अहं न रोदिमि, वयं न रुदिमः। उत्तमम्। अहं देवपूजां करोमि, वयं देवपूजां कुर्मः। उत्तमम्। अहं तस्मै पुस्तकं ददामि, वयं तस्मै पुस्तकं दद्मः। अहं नवीनं युतकं क्रीणामि, वयं नवीनं युतकं क्रीणीमः। अहं देशसेवां करोमि, वयं देशसेवां कुर्मः। अहं सङ्गीतं शृणोमि, वयं सङ्गीतं शृण्मः। पुनः वदतु। अहं सङ्गीतं शृणोमि, वयं सङ्गीतं शृण्मः। अहं नृत्यं करोमि, वयं नृत्यं कुर्मः। अहं नूतनशाटिकां क्रीणामि, वयं नूतनशाटिकां क्रीडीमः। उत्तमम्। अहं ताडितुं न शक्नोमि, वयं ताडितुं न शक्नुमः। अहं ताडयितुं शक्नोमि। पुनः वदतु। अहं ताडयितुं न शक्नोमि, वयं ताडयितुं न शक्नुमः। उत्तमम्। अहं कन्दुकं गृह्णामि, वयं कन्दुकं गृह्णीमः। अहं धनं ददामि, वयं धनं दद्मः। अहं पारितोषकं स्वीकरोमि, वयं पारितोषकं स्वीकुर्मः। अहं कुञ्चिकां ददामि, वयं कुञ्चिकां दद्मः। पुनः वदतु उच्चैः। अहं कुञ्चिकां ददामि, वयं कुञ्चिकां दद्मः। अहं धावितुं शक्नोमि, वयं धावितुं शक्नुमः। अहं मार्जालं गृह्णामि, वयं मार्जालं गृह्णीमः। उत्तमम्। जानामि, जानीमः, गृह्णामि, गृह्णीमः आदि उत्तम पुरुष रूपों में जिस तरह का परिवर्तन होता है यह भी हमने जान लिया। इसलिए इन क्रियापदों का प्रयोग करने में सावधानी बरतनी चाहिए। इदानीं वयम् एकं सुभाषितं शृणुमः। रत्नाकरः किं कुरुते स्वरत्नैः, विन्ध्याचलः किं करिभिः करोति, श्रीखण्डखण्डैः मलयाचलः किं परोपकाराय सतां विभूतयः, परोपकाराय सतां विभूतयः। रत्नाकरः किं कुरुते स्वरत्नैः, विन्ध्याचलः किं करिभिः करोति, श्रीखण्डखण्डैः मलयाचलः किं, श्रीखण्डखण्डैः मलयाचलः किं
परोपकाराय सतां विभूतयः परोपकाराय सतां विभूतयः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। रत्नाकरः इत्युक्ते समुद्रः, सः रत्नगर्भः इत्यपि प्रसिद्धः अस्ति। इत्युक्ते समुद्रस्य अन्तः बहु रत्नानि भवन्ति। वणिक् जनाः रत्नानि स्वीकृत्य विक्रयणं कुर्वन्ति, तेषां जीवनं समृद्धं भवति। समुद्रस्य कोऽपि लाभः अस्ति वा? एवं समुद्रः परोपकारं करोति। एवमेव विन्ध्याचलः भवति। विन्ध्याचलस्य अरण्यं प्रसिद्धं, घनं भवति। वृक्षाणां मध्ये सन्तोषेण गजाः अटन्ति। वृक्षाणां समृद्धिकारणतः गजानामपि समृद्धिः। गजानां समृद्धिकारणतः वनस्य कोऽपि लाभः अस्ति वा? नास्ति। वनं परोपकाराय एव अस्ति। एवमेव मलयाचलः श्रीगन्धनिमित्तं प्रसिद्धः, प्रपञ्चे एव विख्यातः अस्ति। श्रीगन्धस्य सुगन्धः प्रपञ्चे सर्वत्र प्रसरति। एतस्मात् मलयाचलस्य कोऽपि लाभः नास्ति। मलयाचलः परोपकारं करोति। सज्जनानां सम्पदः सन्ति, तेषां शारीरकशक्तिः अस्ति, तेषां बौद्धिकशक्तिः अस्ति, तेषां वाक्शक्तिः अस्ति। एताः सर्वाः शक्तयः परोपकारार्थमेव। सतां विभूतयः परोपकाराय, एवं सुभाषिते परोपकारस्य वर्णनं कृतमस्ति। सुभाषित का अर्थ: समुद्र में रत्न होते हैं, लेकिन समुद्र खुद के लिए उन रत्नों का उपयोग नहीं करता है। विंध्य पर्वत में हाथी रहते हैं, फिर भी वह उन हाथियों का उपयोग नहीं करता। मलय पर्वत भी चंदन वृक्षों का उपयोग खुद के लिए नहीं करता है। इसी तरह सत्पुरुष अपनी संपत्ति की उपयोगिता खुद के लिए न करते हुए दूसरों के लिए करते हैं। इदानीम् अहम् एकां कथां वदामि। कथायाम् अखण्डविश्वासः ज्येष्ठानां विषये अस्ति चेत् कः लाभः भविष्यति इति वर्णितः अस्ति। महाभारतस्य युद्धकालस्य एका घटना। भीष्मः 8 दिनानि यावत् पराक्रमेण युद्धं कृतवान्। पाण्डवपक्षे बहवः वीराः हताः, पाण्डवाः खिन्नाः। तथापि दुर्योधनस्य सन्तोषः न अभवत्। सः चिन्तयति, केवलं भीष्मः पराक्रमं दर्शयति, केवलं क्रीडन् अस्ति, सः एकमपि पाण्डवं न हतवान्। अतः सः भीष्मस्य समीपे आगत्य वदति, भीष्ममहोदय, भवान् अत्यन्तं पराक्रमेण युद्धं कुर्वन् अस्ति सत्यं, परन्तु एकोऽपि पाण्डवः न मृतः। भवान् केवलं क्रीडन् अस्ति, युद्धं कुर्वन् नास्ति इति वदति। तदा भीष्मः कुपितः भवति, खिन्नः अपि भवति। सः एकां प्रतिज्ञां करोति। भीष्मस्य प्रतिज्ञा इत्युक्ते सर्वदा भयङ्करी एव। सः वदति, अहं श्वस्तनयुद्धे एकं वा पाण्डवं मारयामि, अर्जुनं मारयामि, अथवा अर्जुनेन पराजितः भविष्यामि इति प्रतिज्ञां करोति। एषा वार्ता समग्र रणाङ्गणे प्रसृता। सर्वेपि वीराः शृण्वन्ति, पाण्डवाः अपि शृण्वन्ति। सर्वेषां भयमपि भवति। तद्दिने रात्रौ पाण्डवपक्षीयवीराणां निद्रा एव नागता। श्रीकृष्णः अपि चिन्तामग्नः, निद्रां विना यापयति। तस्य चिन्तायाः कारणमस्ति अर्जुनः किं कुर्वन् स्यात्। सः श्वस्तनविषये चिन्तयन् निद्रारहितः स्यात् इति श्रीकृष्णः चिन्तयति। सः उत्थाय अर्जुनस्य प्रकोष्ठं गच्छति। तत्र पश्यति, अर्जुनः सुखेन शयानः अस्ति, निद्रां कुर्वन् अस्ति। तस्य कापि भीतिः नास्ति। श्रीकृष्णः गत्वा उत्थापयति, अर्जुन उत्तिष्ठतु। अर्जुनः उत्तिष्ठति, पृच्छति, किमर्थम् उत्थापितवान्। तदा कृष्णः वदति, भोः अर्जुन, भवान् सुखेन शयानः अस्ति, भीष्मस्य प्रतिज्ञां न श्रुतवान् वा। अर्जुनः वदति, श्रुतवान्। श्रीकृष्णः पुनः पृच्छति, भवतः भीतिः वा उद्विग्नता वा नास्ति वा।
तदा शान्तस्वरेण अर्जुनः वदति, भोः श्रीकृष्णपरमात्मन् अहं भवन्तं शरणं गतवान् अस्मि। मम रक्षणभारः भवतः, मम योगक्षेमस्य चिन्ता भवतः एव। एवं सति भीष्मप्रतिज्ञायाः रक्षणमपि भवतः एव। मम का चिन्ता? मम अतः उद्विग्नता अपि नास्ति, भीतिः अपि नास्ति। अहं भवती सम्पूर्णतया विश्वासं कृतवान् अस्मि, अतः अहं निश्चिन्तः अस्मि। अहो सत्यं खलु, अखण्डविश्वासः एव रक्षति इति। अतः एव श्रीकृष्णः पार्थसारथिः जातः। कथायाः अर्थं ज्ञातवन्तः किल? ज्ञातवन्तः। धन्यवादः, नमो नमः। नमो नमः। इसी के साथ यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद।